ॐ योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ओम शांति शांति शांति। परमश्रद्धेयाः परमपूज्याः अनवरतस्मरणीयाः एतस्य प्रभासतीर्थस्य अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्रीसोमनाथचरणाः, भगवन्तः रसराजप्रभवः, भगवन्तः पुराणपुरुषोत्तमाः, अस्माकं सद्गुरवः पूज्याः गुरवः, शास्त्रप्रणयिनः, विद्याव्यासङ्गिनः, श्रवणभक्तिनिष्ठाः, संस्कृतभाषानुरागिणः, सद्ग्रन्थं सेवमानाः भवन्तः सर्वेऽपि सज्जनाः स्वजनाः। भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन विभोर्वात्सल्येन अद्य पुनरेकवारं वैशाखमासे शुक्लपक्षे अष्टम्यां सोमवासरे एतदनुसारं मई मासस्य पञ्चमे दिनाङ्के पञ्चविंशति-उत्तर-द्विसहस्रतमे वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अस्माभिः अवसरः सम्प्राप्तः। इदमस्ति अस्माकं सर्वेषां परमं सौभाग्यम्। अत्रावसरे भवत्सु विराजमानं परमात्मानं नत्वा भवतां समेषां स्वागतं च कृत्वा पुनरेकवारं मङ्गलाचरणपूर्वकं स्वजीवनं मङ्गलं कर्तुं वयं मिलित्वा विवेकचूडामणिं प्रविशामः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। अत्र विवेकचूडामणौ प्रकरणग्रन्थे भगवत्पादाः यस्य विशिष्टं मार्गदर्शनं कुर्वन्ति तत्र वासनात्यागविधौ यः उपदेशः चलति तद्वयं पुनरेकवारं सावधानेन शृण्मः। जलादिसंसर्गवशात् प्रभूत दुर्गन्धधूता गरुदिव्यवासना संघर्षणेनैव विभाति सम्यग् विधूयमाने सति बाह्यगन्धे। त्रिविधा वासना वर्तते। तत्र लोकवासना, शास्त्रवासना, देहवासना इति तिस्रः वासनाः सन्ति। ताभ्यः वासनाभ्यः यदि अस्माकं निवृत्तिः भवति, पश्चात् स्थितिः कीदृशी भवति तदत्र उक्तं वर्तते। वासनाभ्यः येषां जीवनं युक्तमस्ति किन्तु यदि ताभ्यः निवृत्तं जीवनं पश्चात् कीदृशं भवति
तत्र भगवत्पादाः निगदन्ति, वदन्ति, कथयन्ति च। तर्हि आदौ पदच्छेदः जलादिसंसर्गवशात् प्रभूत दुर्गन्धधूता अगरु दिव्यवासना संघर्षणेन एव विभाति सम्यक् विधूयमाने सति बाह्यगन्धे इति पदच्छेदः। अत्र भगवत्पादाः कथयन्ति जलादिसंसर्गवशात्, सलिलस्य, जलस्य, नीरस्य, पयसः, उदकस्य संसर्गेण अगरु अर्थात् चंदनम, यस्य चंदनस्य दिव्यगन्धः भवति, किन्तु जलादि संसर्गेण यदि तच्चंदनम सदा सर्वदा जले एव भवति, जले एव चंदनस्य स्थितिः भवति चेत् दुर्गन्धयुक्तं तच्चंदनं भवति। काष्ठं वर्तते चंदनस्य। एकः पर्वतः अस्ति, यस्मिन् पर्वते सर्वेपि वृक्षाः चंदनस्य सन्ति, मलयाचल पर्वत। तर्हि मलयाचल पर्वते सर्वेपि वृक्षाः चंदनस्य सन्ति, किन्तु वृक्षस्य भागः, चंदनवृक्षस्य भागः यदि सदा सर्वदा जले भवति, नीरे भवति, पयसि भवति, उदके भवति, वारिणि भवति चेत् तस्मात् चंदनकाष्ठात् दुर्गन्धम् आगच्छति। किन्तु जलात् तच्चंदनं गृहीत्वा पुनः तस्य चंदनस्य घर्षणं क्रियते, पश्चात् पुनः तस्मात् चंदनात् सुगंधम् आयाति। तर्हि अत्र जले पतितं चंदनं दुर्गंधयुक्तं भवति, तद्वत् संसारे पतितम् इदं शरीरं वा इदम् आत्मतत्त्वम् अर्थात् चंदनम्, इदं शरीरम् अर्थात् जलम यदि सदा सर्वदा आत्मतत्त्वम्, आत्मतत्त्वरूपं चंदनं शरीर रूपे जले यदि सदा सर्वदा भविष्यति चेत् तस्मात् दुर्गन्धम् आगमिष्यति। किन्तु यदि ज्ञानेन सह एतस्य चंदनस्य घर्षणं भवति चेत् पुनः एतस्मात् चंदनात् सुगन्धप्राप्तिर्भविष्यति, अत्र संशयः नास्ति। एवं प्रकारेण भगवत्पादैः उक्तं वर्तते। सरलः अयं श्लोकः, किन्तु रूपकत्वेन अत्र भगवत्पादैः चन्दनमर्थात् किं, दुर्गन्धमर्थात् किं, सुगन्धमर्थात् किं, जलमर्थात् किम्, एतत् सर्वं प्रच्छन्नरूपेण प्रोक्तं वर्तते। अस्माभिस्तु तत् सावधानेन अवगन्तव्यं भवति। यदि वयम् अवगच्छामः चेत् ज्ञातुं प्रभवामः। ततश्च अग्रे पुनः कथयति, अन्तःश्रितानन्तदुरन्तवासना धूली विलिप्ता परमात्मवासना प्रज्ञातिसंघर्षणतो विशुद्धा प्रतीयते चन्दनगन्धवत्स्फुटा। एवं प्रकारेण श्लोकः अस्ति। आदौ पदच्छेदः। अन्तः श्रित, अनन्तः दुरंत, वासना धूलि विलिप्ता, परमात्म वासना।
प्रज्ञाति संघर्षणतः विशुद्धा प्रतीयते चंदनगंधवत् स्फुटा इति पदच्छेदः। सावधानेन अस्माभिः तावत् श्रोतव्यं। पुनरेकवारमत्र भगवत्पादाः कथयन्ति विविधाः वासनाः सन्ति। तत्र एका वासना वर्तते परमात्मवासना। परमात्मवासना अर्थात् विशुद्धज्ञानस्य सुगन्धः, विशुद्धज्ञानस्य सुगन्धः। तर्हि विशुद्धं ज्ञानं नाम परमात्मविषयकं ज्ञानम्, आत्मतत्त्वविषयकं ज्ञानं। येन ज्ञानेन यस्मात् ज्ञानात् वा सुगन्धप्राप्तिर्भवति। किन्तु बहुभ्यः जन्मेभ्यः, बहुभ्यः शरीरेभ्यः इयं वासना मनोकल्पितानंत भयंकर वासनाभिः धूलिधूसरिता वर्तते, धूली विलिप्ता। बहूनां जन्मनां प्रभावेण अस्माकं चेतसि, अस्माकं आत्मनि यह विशिष्टः एकः सुगन्धः परमात्मना सुरभिरूपेण स्थापितः वर्तते, तस्य अनुभूतिः न भवति। अत्र एकं ध्यानेन श्रोतव्यं। यथा मृगस्य नाभौ सुगन्धः अस्ति, तद्वत् अन्येषु प्राणिषु परमात्मना यद्यद् वैशिष्ट्यं स्थापितम् अस्ति तत्सर्वमपि वैशिष्ट्यम् एकस्मिन् मनुष्य शरीरे अपि स्थापितं वर्तते। तर्हि मृगस्य नाभौ यः सुगन्धः वर्तते सः सुगन्धः अस्माकं नाभौ अर्थात् मणिपुरचक्रेऽपि वर्तते। किन्तु यावत् कालपर्यन्तं काचित् प्रक्रिया न भवति, काचित् कृपा न भवति, किञ्चित् ज्ञानं न प्राप्यते, विशिष्टाम् अवस्थां न प्राप्यते, तावत् कालपर्यन्तं तस्य अनुभवः न भवति। अत्र भगवत्पादाः कथयन्ति तत्र कारणभूतं तत्त्वं वर्तते अस्माभिः पूर्वजन्मनि बहूनि शरीराणि धृतानि सन्ति, तेन कारणेन सः सुगन्धः आच्छादितः वर्तते, व्याप्तः अस्ति, ते तस्य प्रभावेण व्याप्तिः वर्तते। अतः अत्र उक्तम् अन्तःश्रितानन्त दुरन्त वासना धूली विलिप्ता इति एकः शब्दः अस्ति। अत्र पुनः उक्तं विविधानां जन्मनाम् आवरणेन वासनाभिः धूलिधूसरितम् इदं शरीरम् इति कृत्वा सुगन्धस्य अत्र अनुभवः न भवति। यथा मृगस्य नाभौ कस्तूरी भवति, किन्तु मृगः सर्वत्र अन्वेषणं करोति, सर्वत्र पश्यति, सर्वत्र धावति, किन्तु न प्राप्नोति। किन्तु सः मृगः न जानाति यत् मम नाभौ एव अयं सुगन्धः वर्तते, मया केवलम् आन्तर्मुखी प्रक्रिया कर्तव्या वर्तते, किन्तु तद् ज्ञानं नास्ति। मृगः ज्ञानान्वितः नास्ति, सः न जानाति, मनुष्यः इदं जानाति, तथापि बहूनां जन्मनां वासनाभिः अयं मनुष्यः अपि तत्सर्वं विस्मरति। किन्तु ध्यानेन, ज्ञानेन, सेवया, त्यागेन, दानेन, निष्ठया अर्थात विविधैः उपायैः
एतस्य सुगन्धस्य अनुभवं कर्तुं परमात्मना अवसरः प्रदत्तः वर्तते केवलं मनुष्यजन्मनि। तर्हि अत्र भगवत्पादाः कथयन्ति परमात्मवासना अर्थात् ईश्वरस्य सुगन्धः कीदृशः वर्तते। यथा अत्र अस्माभिः स्मरणं कर्तव्यं भवति। श्रीमद्भागवत महापुराणे नवमस्कन्धे अम्बरीषचरितम् आगच्छति। तत्र उक्तं वर्तते अस्माकं शरीरे यानि अंगानि सन्ति तेषाम् अंगानां कुत्र कुत्र प्रयोगः कर्तव्यः तस्मिन् सन्दर्भे उक्तं वर्तते घ्राणं तुलस्या। अस्माकं नासिका वर्तते, नासिकायाः कार्यं किम् अस्ति तर्हि भगवच्चरणयोः यानि तुलसीदलानि सन्ति भगवच्चरणयोः यः चन्दनस्य लेपः कृतः अस्ति तस्य अनुभवः कर्तव्यः वर्तते। तदर्थं परमात्मना इयं नासिका प्रदत्ता वर्तते घ्राणः वा घ्राणम्। अत्र भगवत्पादाः तत् कथयन्ति यत् परमात्मवासना अर्थात् ईश्वरस्य सुगन्धः अर्थात् यः एकः विशिष्टः गन्धः सुगन्धरूपेण परमात्मना अस्माकं चेतसि स्थापितः वर्तते तस्य अनुभवः भवति। केन भवति तर्हि अत्र उक्तं प्रज्ञाति संघर्षणतः सम्यक् प्रकारेण घर्षणं भवति। अत्र शब्दः प्रयुक्तः वर्तते प्रज्ञाति। प्रकृष्टं विशिष्टं ज्ञानं तेन ज्ञानेन सह यदि घर्षणं क्रियते अर्थात् आत्ममंथनं मनोमंथनं आत्मचिन्तनं ध्यानं साधना एतानि सर्वाण्यपि साधनानि सन्ति घर्षण प्रक्रियायाः। यदि एतैः सह वा एतेषु केनचिदेकेन सह घर्षणं भवति चेत् किं भवति संघर्षणतः तर्हि विशुद्धा अर्थात् प्रतीयते चन्दनगन्धवत्। यथा चन्दनस्य गन्धः अस्ति तादृशः एव कश्चित् विलक्षणः विशिष्टः गन्धः अर्थात् सुरभि अस्मासु अपि वर्तते तस्य अनुभवः भवति। अस्माभिः बाह्य विविध पदार्थेषु गन्धग्रहणाय प्रवृत्तिः क्रियते। तत्र विविधानि द्रव्याणि सन्ति सुगन्धित पदार्थाः सन्ति तत्र धूपः अपि भवति अत्तरमपि भवति उद्वर्तनमपि भवति पुष्पाणि अपि भवन्ति विविधाः पदार्थाः सन्ति येभ्यः पदार्थेभ्यः सुगन्धः आयाति इति अस्माभिः अनुभूयते। किन्तु परमात्मा कथयति मया तादृशः कश्चित् विशिष्टः विलक्षणः सुगन्धः त्वयि अपि स्थापितः वर्तते। ज्ञानेन सह ध्यानेन सह साधनया सह यदि तस्य घर्षणं क्रियते चेत् विशिष्टः गन्धः यः त्वयि मया स्थापितः वर्तते तस्यानुभवः भविष्यति। तत्र अनुभवं कुरु। स्फुटा इति अत्र अन्तिमः शब्दः प्रयुक्तः वर्तते स्पष्टरूपेण। तदर्थं केवलं कल्पना कर्तव्या वा भावः कर्तव्यः यत् सुगन्धः आगतः इति न, अपितु स्फुटा बहूनाम् अनुभवः वर्तते। महापुरुषेषु तादृशः परमात्मगन्धः परमात्मवासना महापुरुषेषु भवति इति बहुभिः अनुभवः कृतः वर्तते। कुत्रचित् स्थाने पुष्पाणि न भवन्ति तथापि पुष्पस्य पुष्पाणां वा गन्धः अस्माभिः अनुभूयते।
किमर्थं सः महापुरुषः अत्र उपस्थितः अस्ति तस्य प्रतीतिं कारयति। सः गन्धः, सः सुगन्धः, तच्चन्दनम्। अत्र चन्दनस्य उल्लेखः कृतः वर्तते, किन्तु चन्दनरूपेण सर्वेषामपि सुगन्धानां प्रतिनिधित्वं करोति चन्दनम्। भगवत्कर्मणि पूजायां भगवतः विविध उपचारेषु एकः उपचारः वर्तते। भगवतः ललाटे अपि भगवतः चरणयोः अपि अस्माभिः चन्दनस्य तिलकं क्रियते, चन्दनस्य लेपः क्रियते। तत्र घर्षणं क्रियते, पश्चात् चन्दनस्य त्रयः गुणाः सन्ति। तत्र विशिष्टरूपेण एकः गुणः वर्तते शीतलता, द्वितीयः गुणः अस्ति सुगन्धः, तृतीयः गुणः अस्ति निर्मलता। किन्तु चन्दनस्य तत् काष्ठं बहुकालपर्यन्तं यदि जले भवति चेत् तस्मात् चन्दनात् एव दुर्गन्धः आगच्छति, दुर्गन्धम् आगच्छति। किन्तु यदा तत् काष्ठं जलात् बहिरागच्छति, पश्चात् तस्य चन्दनस्य यदि घर्षणं क्रियते, घृष्टं घृष्टं पुनरपि पुनः, अत्र उक्तं वर्तते। राजर्षि भर्तृहरिः नीतिशतके कथयति, घृष्टं घृष्टं पुनरपि पुनः चन्दनं चारुगन्धं, छिन्नं छिन्नं पुनरपि पुनः स्वादु चैवैक्षुकाण्डं, दग्धं दग्धं पुनरपि पुनः काञ्चनं कान्तवर्णं, न प्राणान्ते प्रकृति विकृति जायते चोत्तमानाम्। अत्र उक्तमस्ति, त्रीणि उदाहरणानि प्रदत्तानि सन्ति एतस्मिन् श्लोके। न केवलं चन्दनस्य, किन्तु प्रथमम् उदाहरणं दत्तं चन्दनस्य। यथा यथा चन्दनस्य घर्षणं भवति तथा तथा तस्मात् सुगन्धवृद्धिर्भवति। तद्वद् यथा यथा अस्माभिः ज्ञानमार्गः स्वीक्रियते, भक्तिमार्गः स्वीक्रियते, ध्यानमार्गः स्वीक्रियते, साधनामार्गः स्वीक्रियते, सेवामार्गः स्वीक्रियते, तथा तथा एतस्मात् शरीरात् सुगन्धम् अनुभूयते। तर्हि यथा यथा घर्षणं भवति तथा तथा चन्दनवृक्षात्, चन्दनकाष्ठात्, चन्दनात् सुगन्धम् आगच्छति। तद्वत् पुनरेकवारम् उक्तं, घृष्टं घृष्टं पुनरपि पुनः चन्दनं चारुगन्धं, छिन्नं छिन्नं पुनरपि पुनः स्वादु चैवैक्षुकाण्डम्। इक्षुकाण्ड अर्थात् अत्र इक्षुदण्डः, इक्षुदण्डः। यथा यथा छिन्नं छिन्नं, यथा यथा तस्य मर्दनं भवति तथा तथा तस्माद् रसप्राप्तिर्भवति। इक्षुदण्डः, शेरडी। दग्धं दग्धं पुनरपि पुनः काञ्चनं कान्तवर्णं। यदि काञ्चनं नाम सुवर्णं, दग्धं दग्धं वारं वारं पुनः पुनः अग्नौ तपति, तथा तथा तत्र चमत्कृतिः, तथा तथा तत्र शोभावृद्धिः, तथा तथा तस्य सुवर्णस्य यद् सुवर्णतत्त्वं वर्तते तद् बहिरायाति। सुवर्णं कदापि अग्नेः न बिभेति। कारणं सुवर्णं जानाति मम परीक्षणम् अत्रैव भवति। यथा चतुर्भिः कनकं परीक्षते निघर्षणच्छेदनतापताडने तापताडनैः, तथा चतुर्भिः पुरुषं परीक्षते दानेन शीलेन गुणेन कर्मणा। अग्नेः चतस्रः परीक्षाः भवन्ति, तद्वद् मनुष्यस्यापि चतस्रः परीक्षाः सन्ति। तर्हि त्रयाणाम् उदाहरणं प्रदत्तं। यथा यथा चन्दनस्य, अत्र एतत् सर्वं पुनः पुनः कर्तव्यं भवति। एकवारं यदि क्रियते चेत् न भवति। आवृत्ति बोधादपि गरीयसी यदुक्तं वर्तते तद्वत् पुनः पुनः पठनीयं भवति। एकस्य एव ग्रन्थस्य
इति कृत्वा अस्माभिः पुनः प्रतिदिनं प्रातः स्नानं क्रियते, ध्यानं क्रियते, सन्ध्या क्रियते, उपासना क्रियते। कारणं प्रतिदिनस्य अयम् उपक्रमः वर्तते। प्रतिदिनम् एतद् आचरणीयं भवति, एकेन दिवसेन न भवति। यथा एकस्मिन् पक्षे एकवारम् एकादशी आगच्छति चेत् एकादश्याः व्रतम् अस्माभिः क्रियते, तत्तु पक्षे एकवारम् आगच्छति। किन्तु साधना, ज्ञानोपासना एतत्तु प्रतिदिनं नित्यकर्माणि सन्ति, प्रतिदिनं कर्तव्यं भवति। तत्र विशेषतः ज्ञानप्राप्तिः, ध्यानप्राप्तिः, साधना, उपासना, आराधना, सेवा, यात्रा, दानं, करुणा, दया नित्यकर्माणि सन्ति। एतैः कर्मभिः मनुष्यः सुगन्धितः भवति। किन्तु अत्र तु भगवत्पादैः उक्तं वर्तते, विशेषतः विशिष्टेन ज्ञानेन अर्थात् आत्मज्ञानेन सुगन्धप्राप्तिर्भवति। अस्माभिस्तु आदौ तद्द्रष्टव्यं भवति। विविध सुगन्धितपदार्थानाम् उपयोगम् अकृत्वा मया सुगन्धस्यानुभवः क्रियते वा न क्रियते, सुगन्धस्यानुभवः भवति वा न भवति इति आदौ द्रष्टव्यम्। परमात्मना दत्ता वर्तते नासिका, तर्हि एतस्याः उपयोगः कर्तव्यः। अस्माभिः धूपः क्रियते, पश्चात् उच्यते बहु उत्तमः सुगन्धः अस्ति। तद् कर्पूरप्रज्वालनं क्रियते, पश्चात् जनाः वदन्ति, अस्माभिरपि अनुभूयते यद् उत्तमः सुगन्धः अस्ति। किन्तु भगवान् कथयति, भगवत्पादः कथयति यद् एतादृशः एव विलक्षणः विशिष्टः सुगन्धः मया त्वयि स्थापितः वर्तते, तस्यानुभवं कुरु। तर्हि अस्माभिः द्रष्टव्यं, मम शरीरात् वा मम आभ्यन्तरजगतः एतादृशः सुगन्धः आगच्छति वा नागच्छति। न आगच्छति चेत् यात्रा अवशिष्टा वर्तते, आगच्छति चेत् यात्रायाः प्रारम्भः सञ्जातः इति अस्माभिः अवगन्तव्यं भवति। तर्हि इयं यात्रा कर्तव्या वर्तते। इदमेकं प्रमाणं प्रदत्तं वर्तते, यदस्मासु ज्ञानम् आगतं वा न। यदि अस्मासु ज्ञानम् आगच्छति चेत् समये समये अस्माकं शरीरात् सुरभिः आगच्छति, सुगन्धम् आगच्छति, अंतःकरणं शुद्धं भवति। एवञ्च विशुद्धं ज्ञानम् अस्मासु स्थितं स्थिरं च भवति, तदानीम् एव इदं भवितुम् अर्हति इति शास्त्रप्रमाणं वर्तते। भगवत्पादाः कथयन्ति, सम्पूर्णं जीवनम् अस्माकं व्यतीतं भवति, किन्तु अस्माकं शरीरात् सुगन्धः नागच्छति वा सुगन्धं नागच्छति। पश्चात् किं भवति, यदा मनुष्यस्य मृत्युः भवति, इदं शरीरं श्मशानं गच्छति, तत्र अन्तिमक्रिया यत्र यदा भवति, अग्निसंस्कारः यदा भवति, तदानीम् अस्माकं परिवारः यः भवति, सः विचारयति एतस्य अग्निदाह प्रक्रियायां एकं चन्दनकाष्ठं यदि प्राप्यते चेद् वरं। पश्चात् ते कुत्रचित् अन्विष्य एकं लघुचन्दनकाष्ठम् आनीय तत्र स्थापयन्ति। भावः क्रियते, यदत्र यानि काष्ठानि सन्ति तानि सर्वाण्यपि काष्ठानि चन्दनस्य भवन्तु इति भावः क्रियते। किन्तु यदि अस्माभिः प्राप्ते जीवने चन्दनसदृशस्य गन्धस्य अनुभवः कृतः अस्ति चेत् मरणावसरे चन्दनकाष्ठस्य आवश्यकता न भविष्यति। एवमेव शरीरात् सुगन्धप्रसृतिः, सुगन्धव्याप्तिः भविष्यति, अत्र संशयः नास्ति। यात्रायाः अनुभवस्य इदमेकं कार्यं वर्तते। तर्हि अत्र भगवत्पादाः कथयन्ति प्रज्ञाति संघर्षणतो विशुद्धा वासना प्रतीयते अर्थात् अनुभूयते। प्रतीयते अत्र भगवत्पादैः प्रोक्तं वर्तते, प्रतीयते चन्दनगन्धवत् स्फुटरूपेण। भवता न वक्तव्यं भविष्यति यद् मम शरीरात् सुगन्धः आगच्छति, अन्ये वक्ष्यन्ति।
अत्र किमपि सुगन्धितपदार्थः न दृश्यते नावलोक्यते, तथापि अयं गन्धः अयं सुगन्धः कुतः आगच्छति? जनाः परस्परं प्रक्ष्यन्ति वक्ष्यन्ति। तर्हि ज्ञानेन सह यदि अस्माकं घर्षणं भवति, यदि इदं शरीरं केवलं संसारे नास्ति, परमार्थकर्मणि वर्तते, अध्यात्ममार्गे वर्तते, तर्हि एतस्मात् काष्ठात् अपि, किन्तु चन्दनस्य एकः स्वभावः वर्तते। यदि चन्दनम् अस्ति किन्तु यदि घर्षणक्रिया नास्ति चेत् गन्धः नागच्छति। चन्दनं जानाति, सुभाषितकारेणापि उक्तं वर्तते यद् एतस्मिन् लोके सर्वातिशयी विशेषरूपेण सुगन्धः परमात्मना कुत्र स्थापितः? तर्हि उक्तं चन्दनं शीतलं लोके चन्दनादपि चन्द्रमाः। एतस्मिन् लोके चन्दनं सुगन्धयुक्तम् अस्ति, किन्तु चन्दनात् अपि चन्द्रमाः, चन्द्रमाः अर्थात् चन्द्रः निशाकरः चन्दनात् अपि शीतलः वर्तते। चन्द्रचन्दनयोर्मध्ये शीतला साधु संगतिः। चन्दनात् चन्द्रमसः अपि अधिकः शीतलः वा अधिकं शैत्यं, शान्तिः, शीतलता, मधुरता, मृदुता, रुजुता, कोमलता कुत्र वर्तते? तर्हि शीतला साधु संगतिः। महापुरुषाणां संगमः भवति, महापुरुषाणां संगतिः भवति चेत् महापुरुषाणां संगतिः कीदृशी वर्तते? तर्हि चन्दनात् अपि चन्द्रमसः अपि अधिका शीतलता महापुरुषाणां संगतौ वर्तते। अत्र उदाहरणं प्रदत्तं चन्दनस्य। यदा यदा सुगन्धस्य चर्चा निर्गच्छति तदा तदा अस्माभिः चन्दनं स्मर्तव्यं भवति। यदि वयं मिलित्वा चन्दनं स्मरामः चेदर्थः भवति, अर्थात् सर्वेषामपि सुगन्धितपदार्थानां प्रतिनिधित्वं करोति चन्दनं। शास्त्रेषु बहूनि सुभाषितानि सन्ति यत्र चन्दनस्य महिमा गीतः वर्तते। एवञ्च महापुरुषाणां स्वभावः, महापुरुषाणां प्रकृतिः, महापुरुषाणां व्यवहारः अपि चन्दनसदृशः शीतलः भवति। अतः अत्र उक्तं वर्तते अन्तःश्रितानन्तदुरन्तवासना धूली विलिप्ता परमात्मवासना प्रज्ञातिसङ्घर्षणतो विशुद्धा प्रतीयते चन्दनगन्धवत्स्फुटा। एवं प्रकारेण अत्र मनुष्यस्य बहूनां जन्मनां वासना वर्तते। अत्र तिस्रः वासना उक्ता सन्ति, तिस्रः वासनाः उक्ताः सन्ति। तत्र एका वासना वर्तते लोकवासना, द्वितीया वासना वर्तते शास्त्रवासना, तृतीया वासना वर्तते देहवासना। यदा एताभ्यः वासनाभ्यः मुक्तिः भवति, मुक्तिः ज्ञानेन भवति। ये ज्ञानमार्गिणः सन्ति ते सर्वेपि कथयन्ति ऋते ज्ञानान्न मुक्तिः। उपनिषदः इदं वचनं वर्तते। भक्त्या अपि मुक्तिः भवति। मुक्तिः करतले स्थिता। महात्म्यस्य श्रीमद्भागवत महापुराणस्य महात्म्यं वर्तते पद्मपुराणे, तत्र उक्तं वर्तते मुक्तिः करतले स्थिता। अत्र करतले नाम अस्माकं हस्ते। मुक्तिः अस्माकं हस्ते अस्ति। यदि स्वीकर्तव्या अस्ति चेत् अस्माकं हस्ते अस्ति, परहस्ते नास्ति, अन्यस्य हस्ते नास्ति। अर्थात् पराधीनत्वं जीवनं नास्ति। मुक्तिविषये परमात्मना स्वाधीनता प्रदत्ता वर्तते, पराधीनता न प्रदत्ता वर्तते। अतः मुक्तिः करतले स्थिता इति उक्तं। तत्र तु श्रीमद्भागवतात् मुक्तिः इति उक्तं वर्तते। श्रीमद्भागवतान् मुक्तिः, श्रीमद्भागवत महापुराणेन मुक्तिः भवति। तर्हि श्रीमद्भागवत महापुराणे ज्ञानमस्ति, विशुद्धं ज्ञानमस्ति।
श्रीमद्भागवत महापुराणे विशुद्धा भक्तिः अस्ति, तद्वत् श्रीमद्भागवत महापुराणे वैराग्यलाभोऽप्यस्ति। तर्हि भक्त्या ज्ञानेन वैराग्येण तत्त्वेन मुक्तिलाभः वर्तते इति कृत्वा उक्तं मुक्तिः करतले स्थिता। मुक्ति तव करतले अस्ति, अन्यस्य करतले नास्ति। त्वया अन्याश्रयः कर्तव्यः न भविष्यति, कर्तव्यो महदाश्रयः। अन्याश्रयो न कर्तव्यः, कर्तव्यो महदाश्रयः। एकस्य महापुरुषस्य आश्रयः कर्तव्यः स्वजीवने। पूज्यपादानाम् आश्रयः भवतु, भगवत्पादानाम् आश्रयः भवतु, आचार्यपादानाम् आश्रयः भवतु, प्रभुपादानाम् आश्रयः भवतु। कस्यचिदेकस्य महानुभावस्य महापुरुषस्य संसर्गः अस्माभिः प्राप्तव्यः भवति, तेन आत्मलाभः भवति। केनचिदेकेन सुभाषितकारेण अपि उक्तं वर्तते, सेवनीयो महावृक्षः फलच्छाया समन्वितः, यदि दैवात् फलं न स्यात् छाया केन निवार्यते। तर्हि अत्र तत्प्रोक्तं वर्तते। मनुष्यशरीरेऽपि चन्दनवत् सुगन्धः परमात्मना स्थापितः, किन्तु ज्ञानेन सह तस्य घर्षणं भवति चेत् आत्मलाभः भवति, चेत् सुगन्धलाभः भवति, चेत् सुरभिलाभः भवति। एवं प्रकारेण उक्तं वर्तते। तर्हि अत्र अस्माभिः इदं स्वीकर्तव्यम्, इदम् अवगन्तव्यं, यथा चन्दनम् अधिककालं यावत् जले भवति, पश्चात् यस्मात् चन्दनात् सुगन्धमेव आयाति, सुगन्धः एव यस्य चन्दनस्य स्वभावः वर्तते, तस्मात् चन्दनात् अपि दुर्गन्धम् आगच्छति। किमर्थं? जलसंसर्गेण। तद्वत् यावत् कालपर्यन्तं तव लोकसंसर्गः अस्ति, यावत् कालपर्यन्तं तव चेतसि शास्त्रवासना अस्ति, यावत् कालपर्यन्तं त्वयि देहवासना वर्तते, तावत् कालपर्यन्तं सुगन्धलाभः न भविष्यति। किन्तु यदा वासनाभ्यः मुक्तम् आत्मतत्त्वं ज्ञानेन प्रकटितं भविष्यति, पश्चात् त्वं ज्ञातुं शक्नोषि यत् परमात्मना एकः विशिष्टः सुगन्धः मयि अपि स्थापितः वर्तते। अद्य अस्माभिः एकवारं यदि वास्तविकरूपेण मलयाचलपर्वते यच्चन्दनं भवति, तच्चन्दनं यदि कुतश्चित् प्राप्यते चेदस्माभिः तस्य चन्दनस्य एकः संसर्गः कर्तव्यः। परमात्मनः इदमेकम् उत्कृष्टं सर्जनं वर्तते, इयम् उत्कृष्टा रचना वर्तते। तस्याः रचनायाः तस्य सुगन्धस्य अस्माभिः अनुभवः कर्तव्यः। आदौ चन्दनस्य, पश्चात् तादृशः एव गन्धः, तादृश एव सुगन्धः अस्मासु अपि परमात्मना स्थापितः वर्तते, तस्य अनुभवः कर्तव्यः ज्ञानेन ध्यानेन साधनया वा। अस्तु, कालः सञ्जातः। द्वाभ्यां श्लोकाभ्यां सत्रमिदं भगवच्चरणयोः समर्प्यते। धर्मस्य विजयो भूयाद् धर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। ॐ